सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। श्रीललितासहस्रनामस्तोत्रं ऋषिच्छन्दो ध्यानानि। अस्य श्रीललिता दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः, अनुष्टुप्छन्दः, श्रीललिता परमेश्वरी देवता, श्रीमद्भवकूटेति बीजं, मध्यकूटेति शक्तिः, शक्तिकूटेति कीलकं, मूलप्रकृतिरिति ध्यानं। श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा सकलचिन्तितफलव्याप्त्यर्थे जपे विनियोगः। ध्यानं: सिन्दूरारुणविग्रहां त्रिनयना माणिक्यमौलीस्फुरत् तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यां मणिपूर्णरत्नचषकं रक्तोत्फलं बिभ्रतीं सौम्यां रक्तकटस्थरक्तचरणां ध्यायेत् परामम्बिकां। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुदां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेशनां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचाभाम् अणिमादिभिरावृतां मयूखैः अहमित्येव भावये भवानीम्। ॐ श्री महादेव्यै नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्ड सम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूप पाशाट्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद् ब्रह्माण्डमण्डला चम्बकाशोकपुन्नाग सौगन्धिकरसत्कजा कुरुविन्दमणिश्रेणी कनत्कोडीरमण्डिता अष्टमी चन्द्र बिभ्राज दलिगस्थलशोभिता मुखचन्द्रकलङ्गाभा मृगनाभिविशेषका वदनस्मर माङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाह चलन् मीनाबलोचना नवचम्बक पुष्पाभ नासा दण्डविराजिता ताराकान्ति तिरस्कारी नासाभरणभासुरा कदम्ब मञ्जरी क्लुप्त कर्णपूर मनोहरा ताडङ्गयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकबोलभूः नवबिन्द्रुब बिम्बश्री नक्का नीरदनक्षदा शुद्ध विद्याङ्कुराकार द्विज पङ्क्तिद्वयोज्ज्वला कर्पूरवीडि कामोद समाकर्ष दिगन्धरा निज सल्लाभ माधुर्य विनिर्भक्षित कच्छबी मन्दस्मित प्रभापूर मज्जत् कामेश मानसा अनाकलित सादृश्य चिबुक श्री विराजिता कामेश बद्ध माङ्गल्य सूत्र शोभित कन्दरा कनकाङ्गद केयूर कमनीय भुजान्विता रत्नग्रैवेक चिन्ताकलोल मुक्ताफलान्विता कामेश्वर प्रेम रत्नमणि प्रतिपणस्तनि नाभ्यालवाल रोमाळि लता फलकुजद्वयी लक्ष रोमल दादार दासमुन्नेय मध्यमा स्तनभारदलं मध्य पट्ट बन्धवलित्रया अरुण अरुण कौसुम्भ वस्त्र भास्वत्कडीदडी रत्नकिङ्गिणि कारम्य रशनादामभूषिता कामेशक्नाथ सौभाग्य मार्दवोरुद्वयान्विता माणिक्य मकुडाकार जानुद्वय विराजिता इन्द्रगोप परीक्षिप्त स्मरतूणावजङ्गिका गूढगुल्फा कूर्म पृष्ठो जयिष्णु प्रपदान्विता नगदीदिति संचन्न नम जनतमो गुणां पदद्वय प्रभाजाल पराकृत सरोरुगा शिञ्जानमनि मञ्जीर मण्डित श्रीपदाम्बुजा मराळीमन्दगमना महालावण्यशैवदिः सर्वारुणा नवन्द्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्गस्था शिवा स्वाधीनवल्लभा सुमेरु मध्य शृङ्गस्था श्रीमन्नगरनायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माडवी संस्था कदं भवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी देवर्षीगण सङ्कात स्तूयमानात्मवैभवा भण्डासुरेन्द्र पदोदुक्ता शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्दूर व्रजसेविता अश्वारूढा दुष्टकाश कोटि कोटिभिरावृता रक्षक्रराजरदारूढ सर्वायुध परिष्कृता गेयचक्ररदारूढ मन्त्रिणी परिसेविता गिरिचक्ररदारूढ दण्डनादा पुरस्कृता ज्वालामालिनी काक्षिप्त वह्नि प्रागार मध्यगा भण्ड सैन्य वधोदुक्त शक्ति विक्रमहर्षिता नित्य पराक्रमाडोप निरीक्षण समुत्सुका भण्डपुत्र वधोदुक्त बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचित विशङ्कपदतोषिता विशुक्रप्राण हरण वाराही वीरनन्दिता कामेश्वर मुखालोक कल्पित श्री गणेश्वरा महागणेश निर्विघ्न विघ्नेन्द्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्थ वर्षिणि कराङ्गुलिक कोपन नारायण दशाकृतिः महापाशुपतास्त्राक्ति निर्दग्धासुर सैनिका कामेश्वरास्त्र निर्दग्धा सबण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संसुत वैभव हर नेत्राग्नि संदग्ध काम संजीवनौषधिः श्रीमद्भवकूडैक स्वरूपं कपङ्कजा खड्डान्तकडि पर्यन्त मध्य कूटस्वरूपिणि शक्तिकूडैक तावन्न खड्यदोभागधारिणि मूलमन्त्रात्मिका मूलकूटत्रय कळेबरा कुलामृतैक रसिका कुल सङ्गेतपालिनी कुलाङ्गना कुलाङ्गस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचार तत्परा मूलाधारैक निलया ब्रह्म ग्रन्थि विभेदिनीः मणिपूरान्त रुद्रा विष्णु ग्रन्थि विभेदिनी आज्ञाचक्रान्तराळस्था रुद्र ग्रन्थि विभेदिनी सहस्राराम्बुजारूढा सुधा साराभिवर्षिणि तडिलदा समरुजि षट्चक्रोपरि संस्थिता महाशक्ति कुण्डलिनी विसतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्ति भक्त सौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्याभयापहा शाम्भवी शारदाराध्या शर्वाणि शर्मदायिनी शाङ्करी श्रीगरी साध्वी शरच्चन्द्रनिभानना शादोदरी शान्तिमदी निराधारा निरञ्जना निर्लेपा निर्मला। നിത്യ നിരാകാര നിരാകുല നിർഗുണ നിഷ്കല ശാന്ത നിഷ്കാമ നിരുപപ്ലവ നിത്യമുക്ത നിർവികാര നിഷ്പ്രപഞ്ച നിരാശ്രയ നിത്യശുദ്ധ നിത്യബുദ്ധ നിരവധ്യ നിരന്തര നിഷ്കരണ നിഷ്കളങ്ക നിരുപാതിർ നിരീശ്വര നീരാകാരാഗമദനൈ നിർമ്മദാ മദനാശിനി നിശ്ചിന്ത നിരഹങ്കാര നിർമോഹ മോഹനാശിനി നിർമ്മമ മമദാഹന്ത്രി നിഷ്പാപ പാപനാശിനി നിഷ്ക്രോധ ക്രോധ ശമനി നിർലോഭാലോപനാശിനി നിസംശയ സംശയഗ്നി നിർഭവ ഭവനാശിനി നിർവികൽപ നിരാബാധ നിർഭേദ ഭേദനാശിനി നിർനാശ മൃത്യുമദനി നിഷ്ക്രിയ നിഷ്പരിഗ്രഹ നിസ്തുല നീലജിഗുര നിരപായ നിരത്യയ ദുർലഭ ദുർഗമ ദുർഗാ ദുഃഖ ഹന്ത്രി സുഖപ്രദ ദുഷ്ടദൂര ദുരാചാര ശമനി ദോഷവർജിത സർവജ്ഞ സാന്ദ്ര കരുണ സമാനാതീതവർജിത സർവശക്തിമയി സർവമംഗള സദ്ഗതിപ്രദ സർവേശ്വരി സർവമയി സർവമന്ത്രസ്വരൂപിണി സർവയന്ത്രാത്മിക സർവതന്ത്രരൂപ മനോന്മനി മാഹേശ്വരി മഹാദേവി മഹാലക്ഷ്മി മൃഡപ്രിയ മഹാരൂപ മഹാപൂജ്യ മഹാപാതകനാശിനി മഹാമായ മഹാസത്വ മഹാശക്തിർമഹാരഥി മഹാഭോഗ മഹേശ്വര്യ മഹാവീര്യ മഹാബല മഹാബുദ്ധിർ മഹാസിദ്ധിർ മഹായോഗേശ്വരേശ്വരി മഹാതന്ത്ര മഹാമന്ത്ര മഹായന്ത്ര മഹാസന മഹായാഗ ക്രമാരാധ്യ മഹാഭൈരവ പൂജിത മഹേശ്വര മഹാകൽപ മഹാതാണ്ഡവ സാക്ഷിണി മഹാകാമേശ മഹിഷി മഹാത്രിപുര സുന്ദരി ചതുഷ്ഷഷ്ട്യുപചാരാഢ്യ ചതുഷ്ഷഷ്ടികലാമയി മഹാചതുഷ്ഷഷ്ടികോടി യോഗിനി ഗണസേവിത മനുവിദ്യ ചന്ദ്രവിദ്യ ചന്ദ്രമണ്ഡല മധ്യക ചാരുരൂപ ചാരുഹാസ ചാരു ചന്ദ്രകലാധര ചരാചര ജഗന്നാഥ ചക്രരാജനികേതന പാർവതി പത്മനയന പത്മരാഗ സമപ്രഭ പഞ്ചപ്രേതാസനാസീന പഞ്ചബ്രഹ്മസ്വരൂപിണി ചിന്മയി പരമാനന്ദ വിജ്ഞാന ഘനരൂപിണി ധ്യാനധ്യാതൃ ധ്യേയരൂപ ധർമ്മ ധർമ്മ വിവർജിത വിശ്വരൂപ ജാഗ്രിണി സ്വപന്തിതൈ ച സാത്മിക സുപ്ത പ്രാക്ടാത്മിക തുര്യ സർവാവസ്ഥ വിവർജിത സൃഷ്ടികർത്രി ബ്രഹ്മരൂപ ഗോത്രി ഗോവിന്ദരൂപിണി സംഹരണി രുദ്രരൂപ തിരോധാനഗരീശ്വരി സദാശിവാനുഗ്രഹദ പഞ്ചകൃത്യപരായണ ഭാനുമണ്ഡല മധ്യസ്ഥ ഭൈരവി ഭഗമാലിനി പത്മാസന ഭഗവതി പത്മനാഭ സഹോദരി ഉന്മേഷന്മിഷോത്പന്ന വിപന്ന ഭുവനാവലി സഹസ്രശീർഷവദന സഹസ്രാക്ഷി സഹസ്രപാദ് ആ ബ്രഹ്മകീട ജനനി വർണ്ണാശ്രമ വിദായിനി നിജാജ്ഞാരൂപ നിഗമ പുണ്യ പുണ്യഫലപ്രദ ശ്രുതി സീമന്ത സിന്ധൂരി കൃതപാദാംശ ധൂളിക സകലാഗമ സന്തോഹ ശുക്തി സമ്പുടമൗക്തിക പുരുഷാർത്ഥ പ്രദാ പൂർണ്ണ ഭോഗിനി ഭുവനേശ്വരി അംബികാനാദിനിധന ഹരി ബ്രഹ്മേന്ദ്ര സേവിത നാരായണി നാദരൂപ നാമരൂപ വിവർജിത ഹ്രീങ്കാരി ഹ്രീമതി ഹൃദയ ഹേയോപദയ വർജിത രാജരാജാർച്ചിത രാജ്ഞി രമ്യ രാജീവലോചന രഞ്ജനി രമണി രസ്യ രണത് കിങ്കണി മേഖല രമ രാഗേന്ദു വദന രതി രൂപാരതി പ്രിയ രക്ഷാകരി രാക്ഷസഗ്നി രാമ രമണലംബട കാമ്യ കാമ കലാരൂപ കദംബ കുസുമ പ്രിയ കല്യാണി ജഗതി കന്ദ കരുണ രസസാഗര കലാവതി കലാലാഭ കാന്ത കാദംബരി പ്രിയ വരദാ വാമനയന വാരുണി മദവിഹുല വിശ്വാധിക വേദ വേദ്യ വിന്ധ്യാചല നിവാസിനി വിധാത്രി വേദ ജനനി വിഷ്ണു മായാവിലാസിനി ക്ഷേത്രസ്വരൂപ ക്ഷേത്രേശി ക്ഷേത്ര ക്ഷേത്രജ്ഞപാലിനി ക്ഷേവൃതി വിനിർമുക്ത ക്ഷേത്രപാല സമർച്ചിത വിജയ വിമല വന്ധ്യ വന്ദാരുജനവത്സല വാഗ്വാദിനി വാമകേശി ഭഗ്നിമണ്ഡലവാസിനി ഭക്തിമത്കൽപലതിക പശുപാശ വിമോചിനി സംഹൃദാശേഷ പാഷണ്ഡ സദാചാര പ്രവർത്തിക താപത്രയാഗ്നി സന്തപ്ത സമാഹ്ലാദന ചന്ദ്രിക തരുണി താപസാരാധ്യ തനുമധ്യ തമോപക ചിതിസ്തദപദലക്ഷാർത്ഥ ചിതൈകരസ്വരൂപിണി സ്വാത്മാനന്ദന വിഭൂത ബ്രഹ്മാദ്യാനന്ദ സന്തതിഃ പരാപ്രത്യക്ഷിതീരൂപ പശ്യന്തി പരദേവത മധ്യമാ വൈഖരി രൂപ ഭക്തമാനസാംസിക കാമേശ്വര പ്രാണനാഡി കൃതജ്ഞ കാമപൂജിത ശൃംഗരരസ സമ്പൂർണ്ണ ജയ ജാലന്ധരസ്ഥിത ഓഡ്യാനപീഠ നിലയ ബിന്ദു മണ്ഡലവാസിനി രഘോയഗ ക്രമാരാധ്യ രഹസ്തർപ്പണ തർപ്പിത സത്യപ്രസാദിനി വിശ്വസാക്ഷിനി സാക്ഷിവർജിത ഷടംഗദേവത യുക്ത ഷഡ്ഗുണ്യ പരിപൂരിത നിത്യാക്ലിന നിരുപമ നിർവാണ സുഖദായിനി നിത്യ ഷോഡശികാരൂപ ശ്രീകണ്ഠാർത്ഥ ശരീരിണി പ്രഭാവതി പ്രഭാരൂപ പ്രസിദ്ധ പരമേശ്വരി മൂലപ്രകൃതി അവ്യക്ത വ്യക്ത വ്യക്തസ്വരൂപിണി വ്യാപിനി വിവിധാകാര വിദ്യാ വിദ്യാസ്വരൂപിണി മഹാകാമേശ നയന കുമുള ആഹ്ലാദ കൗമുദി ഭക്തഹാർദതമോഭേദ ഭാനുമദ്ഭാനുസന്തതി ശിവദൂതി ശിവാരാധ്യ ശിവമൂർത്തി ശിവങ്കരി ശിവപ്രിയ ശിവപര ശിഷ്ടേശ ശിഷ്ടപൂജിത അപ്രമേയ സ്വപ്രകാശ മനോവാചമഗോചര ചിക്ചക്തിശ്ചേതനാരൂപ ജഡശക്തിർജടാത്മിക ഗായത്രി വ്യാകൃതി സന്ധ്യ ദ്വിജവൃന്ദ നിഷേവിത തത്വസന തത്വമയി പഞ്ചകോശാന്തരസ്ഥിത നിസീമ മഹിമ നിത്യ യൗവന മദശാലിനി മദകൂർണിത രക്താക്ഷി മദപാടലഗണ്ഡഭൂഃ ചന്ദനദ്രവദിന്ദാംഗി ചാമ്പേയ കുസുമപ്രിയ കുശല കോമളാകാര കുലുകുല്ല കുലേശ്വരി കുലകുണ്ടാലയ കൗലമാർഗ തത്പര സേവിത കുമാരഗണനാദാംബ തുഷ്ടി പുഷ്ടിർമതിർധൃതി ശാന്തി സ്വസ്തിമതി കാന്തി നന്ദിനി വിഘ്നനാശിനി തേജോവതി ത്രിനയന ലോലാക്ഷി കാമരൂപിണി മാലിനി ഹംസിനി മാതാ മലയ ചലവാസിനി സുമികി നളിനി സുബ്രു ശോഭന സുരനായിക കാലകണ്ഠി കാന്തിമതി ക്ഷോഭിണി സൂക്ഷ്മരൂപിണി വജ്രേശ്വരി വാമദേവി വയോവസ്ഥാ വിവർജിത സിദ്ധേശ്വരി സിദ്ധവിദ്യ സിദ്ധമാതാ യശസ്വിനി വിശുദ്ധി ചക്ര നിലയ രക്തവർണാതലോചന खड्वांगादि प्रकरणा वदनैक समन्विता पायसाग्न प्रियात्वस्था पशुलोक भयंकरी अमृतादि महाशक्ति समृद्ध डागिनीश्वरी अनाहताब्जनिलया श्यामा भवदनद्वया दंष्ट्रोज्वला क्षमाराधिधर रुद्र संस्थिता कालरात्रादि सक्तौका वृदा सिद्धौदन प्रिया महावीरेन्द्र वरदा रक्किन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुधा वज्राधिकायुधोपेदा डामिर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडान प्रीतमानसा समस्त भक्त सुखदा लक्किन्यम्बा स्वरूपिणी स्वादिष्टानां भुजगदा चतुर्वक्त्र मनोहरा शूलादायुध संपन्ना पीत वर्णाधिगर्भिता मेधोनिष्ठा मधुप्रीता। भङ्गिन्यादिसमन्विता दद्यनासक्तहृदया कागिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रादिसंसिता अङ्कुशादि प्रकरणा वदरादि निषेविता मुग्धौदन सत्तचित्ता सकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्ति समन्विता हरिद्रानैकरसिका हागिनी रूपधारिणी सहस्रदल पद्मस्थ सर्ववर्णोपशोभिता सर्ववधुर शुक्ला संस्थिता सर्वतोमुखी सर्वौदन प्रीतचित्ता यकिन्यम्बा स्वरूपिणी स्वादा स्वधा निर्मेधा श्रुति संस्कृतनुत्तमा पुण्यकीर्ति पुण्यलभ्य पुण्यश्रवण कीर्तना पुलोमजार्चिता बन्धमोजिनी बर्बराळगा विमर्शरूपिणी विद्या वियदादि जगत् प्रसूः सर्वव्याधि प्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्ष निषेविता ताम्बूलपूरितमुखी डामिनी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मुराणि मित्ररूपिणी नित्यतृप्ता भक्तनिधि नियन्त्री निखिलेश्वरी मैत्रादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्ति परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसा मत्ता मातृका वर्णरूपिणी महाकैलासनिलया मृलानमुदोर्लदा महनीया दयामूर्ति महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविदा श्री षोडसाक्षरी विद्या त्रिकूडा कामकौटिका कटाक्षकिङ्गिरी भूता कमला कोटिसेविदा शिरस्थिता चन्द्रनिभा फालस्येन्द्रधनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायिनी दैत्यहन्त्री दक्षयज्ञविनाशिनी धरान्दोलित दीर्घाक्षी दहरासोज्वलोन्मुखी गुरुमूर्तिर्गुणनिधि गोमाता गुह जन्मभूः देवेशी दण्डनीतिस्थ दहर आकाशरूपिणी प्रतिपन्मुख्य राकान्ता तिथि पूजिता कलात्मिका कलानादा काव्यालाप विनोदिनी सचामर रमावाणी सव्य दक्षिण सेविता आदिशक्ति रमेयात्मा परमा पावनाकृतिः अनेक कोटि ब्रह्माण्ड जननी दिव्य विग्रह क्लींकारी केवल गुह्य कैवल्य पददायिनी त्रिपुरा त्रिवदुद्यन्ता त्रिमूर्ति दिशरेश्वरी त्रक्षरी दिव्य गण्डाद्य सिन्दूर तिलकाञ्चिता उमा शैलेन्द्र तनया गौरी गन्धर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिच्छेद्य ज्ञानदा ज्ञान विग्रह सर्व वेदान्त संवेद्य सत्यानंद स्वरूपिणी लोभामुद्रार्चिता लीलाकृत ब्रह्माण्ड मण्डला अदृश्य दृश्य रहिता विघ्न त्रिवेदवर्जिता योगिनी योगदा योग्या योगानंदा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदा सद्रूपधारिणी अष्टमूर्ति रजाजैत्री लौकयात्रा विदायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्यैक्यस्वरूपिणी बृहति ब्राह्मिणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्य शुभकरी शोभना सुलभागतिः राजराजेश्वरी राजदायिनी राजवल्लभा राजकृपा राजपीड निवेशित निजाश्रिता राजलक्ष्मी कोशनादा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सद्य सन्धा सागरमेखला दीक्षिता दैत्य शमिनी सर्वलोकवशङ्करी सर्वतदात्री सावित्री सच्चिदानन्द रूपिणी देशकाल परिच्छिन्न सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधि विनिर्मुक्ता सदा शिवपति प्रदा संप्रदायेश्वरी साध्वी गुरुमण्डल रूपिणी कुलोत्तीर्णा भगाराध्य माया मधुमधीमहि गणाम्बागुह्यकाराध्य कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्ति रूपिणी सनकादि समाराध्य शिव ज्ञानप्रदायिनी चित्कलानंद कलिका प्रेम रूपा प्रियंगिरी नाम पारायण प्रीता नंदी विद्या नरेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्ति रूपिणी लास्य प्रिया लयकरी लजा रंबादि वंदिता भवदाव सुधा वृष्टि पापारण्य दवानला दौर्भाग्यतूल वातूल जरा द्वंद्र विप्रभा भाग्यादि चंद्रिका भक्त चित्त केकी कना कना रोग पर्वत दंबोली मृत्यु दारु कुडारिका महेश्वरी महाकाली महाग्रसा महासना अपर्णा चंडिका चंड मुंडा सुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदा त्रिसुभगा त्र्यंबका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती दुदितरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाडली कुसुमप्रिया महदीमेरु निलया मंदार कुसुमप्रिया विराराढ्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्ड भैरवाराध्या मन्त्रिण्यन्यस्य राज्यदूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कबर्दिनी कलामाला कामदुःकामरूपिणी कलानिधि काव्यकला रसज्ञा रसशैवधिः पुष्टा पुराधना पूजा पुष्करा पुष्करेक्षणा परं ज्योति परं धाम परमाणु परात्परा पाशहस्ता पाशहन्त्री परमन्त्र विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानस हंसिका सत्यप्रदा सत्यरूपा सर्वान्तर्यामिणी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवत्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत् पीडरूपिणी विशृङ्खला विविक्तस्था वीरमाता प्रसूः मुकुन्दा मुक्ति निलया मूल विग्रहरूपिणी भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्ति रुद्धाम वैभवावरणरूपिणी जन्म मृत्यु जरा तत्त्व जन विश्रान्तिदायिनी सर्वोपनिषदुष्कृत्या शान्त्यतीत कलात्मिका गम्भीरा गगनान्तस्था गर्भिदागानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थ विग्रह कार्यकारण निर्मुक्ता कामकेळितरङ्गिता कनत्कनक ताडङ्गा लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुक्ता शुप्रप्रसादिनी अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा त्रयी त्रिवर्ग निलया त्रिसा त्रिपुरमालिनी निरामया निरालंबा स्वात्मा रामा सुधा श्रुतिः संसार पंग निर्मग्न समुद्रण पंडिता यज्ञप्रिया यज्ञकर्त्री यजमान स्वरूपिणी धर्माधारा धनाध्यक्ष धनधान्य विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयो निर्योनि निलया कूटस्थाकुलरूपिणी वीरगोष्ठी प्रिया वीरा नष्कर्म्यानादरूपिणी विज्ञानकल नाकल्य विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमृत स्वरूपिणी सामगान प्रिया सौम्या सदा शिव कुटुंबिनी सव्यापसव्य मार्गस्थ सर्वापाद्वि निवारिणी स्वस्थ स्वभाव मधुरा धीरा धीर समर्चिता चैतन्यार्घ्य समाराध्य चैतन्य कुसुम प्रिया सदोतिदा सदातुष्टा तरुणादित्य पाडला दक्षिणा दक्षिणाराध्य धर स्मेर मुखांबुजा कौलिनी केवलानर्घ्य कैवल्य पददायिनी स्तोत्र प्रिया श्रुतिमதி श्रुति संस्कृत वैभव मनस्विनी मानवती महेशी मंगलाकृतिः विश्वमाता जगदात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोन्मयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंच प्रेत पंचादिशायिनी पंचमी पंचभूतेशी पंचसख्योपचारिणी शाश्वती शाश्वतीश्वर्या शर्मदा शंभुमोहिनी धराधरा सुधाधन्य धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बंधुक कुसुम प्रख्या बाला लीला विनोदिनी सुमंगली सुखगिरी सुवेशाट्या सुवासिनी सुवास्य नर्चन प्रीता शोभना शुद्ध मानस बिंदु तर्पण संतुष्टा पूर्वजा त्रिपुरांबिका दशमुद्रा समाराध्य त्रिपुरा श्रीवशंकरी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपिणी योनिमुद्रा त्रिकंठेशी त्रिगुणांबा त्रिकोणका अनत्काबुध चारित्र वांछितार्थ प्रदायिनी अभ्यास करुणा अभ्यासादिशज्ञाता षडान्वितरूपिणी अव्याजकरुणामूर्ति अज्ञानन्द्वाददीपिका आबालगोपविदिता सर्वानुलघ्य शासना श्रीचक्रराजनिलया श्रीमत् त्रिपुरसुन्दरी श्री शिव शिव शक्तैक रूपिणी ललिताम्बिका एवं श्री ललितादेव्यां नाम्नां सहस्रकं जगुः। इति श्री ब्रह्माण्डपुराणे उत्तरखण्डे श्री ऐगिरिवागस्य संवादे श्री ललिता सहस्रनाम स्तोत्रकथनं नाम द्वितीयोऽध्यायः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तुते। नारायण अखिल गुरु भगवन् नमस्ते।